अथ ऐतरीय उपनिषद प्रथम अध्यायः तृतीय खण्डम् द्वितीय भागः। स इक्ष्यत कथं नीदं मत्कृत स्यादिति, स इक्ष्यत कतरेण प्रपत्या इति, स इक्ष्यत यदि वाचा अभिव्याहृतं यदि प्राणिनाभिप्राणितं, यदि चक्षुषा दृष्टं, यदि श्रोत्रेण श्रुतं, यदि त्वचा स्पृष्टं, यदि मनसा ध्यातां, यदि अपानेनाभ्यपानितं, यदि शिश्नेन विसृष्टम्, अथ कोऽहमिति। स एतमेव सीमानं विदार्ययितया द्वारा प्रापद्यत, सैषा विद्रुतिरिनाम द्वाहा तदेत नन्दनं तस्य त्रय आवसथास्त्रयः स्वप्ना अयमावसथ इति। अस्यमेव अर्थः अस्ति परमेश्वरहि केवलं चेतनवस्तु रूपेण स्वीक्रियते, सर्वाः शक्तयः तस्यैव। स परमात्मा परं ब्रह्म परमेश्वर अलचितवान् इदं देहेन्द्रियाणि विना कथं वा अहं स्थातुं पारयिष्यामि, अधिकं तु सः परमात्मा आलोचितवान् कस्मिन् पथि अस्य देहस्य मध्ये सः प्रवेशं करिष्यति। यदि वागिन्द्रियस्य वाक्यमेव हारद्वारा घ्राणस्य आघ्राणेन चक्षुषः दर्शनेन कर्णाभ्यां श्रवणेन त्वचः स्पर्शेन मनसः चिन्तनेन अपानस्य अधगमनेन शिश्नस्य विसृष्टिकरणेन स्वस्वशक्तिद्वारा यदि भविष्यति तर्हि अहं कः, अर्थात् अहं कथं साधकस्य अनुभूतिगम्यः भविष्यामि यदि सर्वाणि इन्द्रियाणि स्वयं सक्रियाणि भविष्यन्ति, तर्हि मम को वाः किं वा योगदानं तत्र भविष्यति इति मत्समक्षे महति चिन्ता वर्तते। पुनरपि परमात्मा परं ब्रह्म परमेश्वरः कथयति, परमेश्वरः पुनः कथयति, मस्तकस्थ सीमानं विदीर्य ब्रह्मरन्ध्रद्वारेण शरीरं प्रविष्टवान् परमेश्वर परमात्मा परं ब्रह्म। इदं द्वारं विवृतिनाम्ना प्रसिद्धं सुप्रसिद्धम् इत्थम् इदं द्वारं ब्रह्मानन्दप्राप्तेः रूपाय एव। सः जीवभूतस्य आत्मनः वासस्थानत्रयं स्वप्नत्रयं दक्षिणचक्षुः तस्य निवासः, मनः एकं निवासः, तथैव
हृदयाकाशः एकः निवासः। अतः परं पुनः परमात्मा परं ब्रह्म कथयितुं प्रारब्धवान्। स चातभूतान्यभिक्षेक्षेत् किमिहान्यं वावदीशदिति, स एतमेव पुरुषं ब्रह्म ततमपश्यदिदमदर्शमति। एवं प्रकारेण परमेश्वर परं ब्रह्म परमात्मा जीवसन् अहं मनुष्यः, अहम् अंधः, अहम् सुखी इत्यादि रूपेण आकाशादि पंच महाभूतवर्गम् स्वेन साकम् अभिन्न रूपेण ज्ञातवान्। वाक्येन च तत्सर्वम् अर्थात् आत्मन कथनम् अव्यक्तम् अकरत्। शरीरादि व्यतिरिक्त आत्मन कथनम् किं कवः कथयिष्यति, कथयितुं पारयिष्यति, ज्ञातुं पारयिष्यति वा? सः जीव ततः परम् इत्थं हृदयपुरुषायि पुरुषं सर्वव्यापी बृहत्तमरूपेण ज्ञातवान्। अकथयच्च अहं मम आत्मस्वरूपं दृष्टवान्। ओ तत्र भवतां भवतीनां विनीतशतपथी रवीन्द्रः। धन्यवादः। हरि ओम्।